नमस्ते प्रिय प्रेक्षकाः। अत्र मेल्पत्तूर् नारायणभट्टपादेन विरचितात् श्रीमन्नारायणीयात् हिरण्याक्षवधवुं भूदेव्याः मोचनं च इति 13 दशकात् समुद्धृतः द्वितीयः श्लोकः अहमत्र पठामि। भवन्तः सर्वे श्लोकमिमं पठन्तु। समायावी विष्णुर्हरति भवदीयां वसुमतीं प्रभो कष्टं कष्टं किमिदमिति तेनाभिगदितः नदन् क्वासौ क्वासाविधि स मुनिना दर्शितवधः धरणिधरमुद्यन्तमुदगात्। अथ श्लोकस्य पदच्छेदः। सः मायावी विष्णुर्हरति भवदीयां वसुमतीं प्रभो कष्टं कष्टं किम् इदम् इति तेन अभिगदितः नदन् क्व असौ इति सः मुनिना दर्शितवधः भवन्तं सम्प्रापद् धरणिधरम् उद्यन्तम् उदगात्। अनन्तरं श्लोकस्य अस्य अन्वयः। हे प्रभो, मायावी सः विष्णुः भवदीयां वसुमतीं हरति कष्टं कष्टं किम् इति तेन अभिगदितः सः असौ क्व इति नदन् तेन मुनिना दर्शितवधः धरणीधरम् उदगाद् उद्यन्तं भवन्तं सम्प्रापत्। अतः परं श्लोकस्य सारांशश्च। सः मायावडुः विष्णुः भवत्हस्तात् भूमिदेवीम् अपहृतवान् अस्ति। हे स्वामिन्, कष्टं भवत्येतत् इदं किम्? इत्थं भाषमाणस्य नारदमुनेः वाचं निशम्य कुत्रास्ति सः विष्णुः इति गर्जित्वा श्रीमदा नारदेन नीयमानया रथ्यया सञ्चरन् भूमिदेवीम् ऊढ्वा जलात् उद्धरन्तं भवन्तं प्राप। धन्यवादः।